सर्वेभ्यो नमः। संस्कृतभाषानिबद्धानि चत्वारि प्रकाशनानि सद्यो मया सम्प्राप्तानि। तानि च अधिकृत्य यथामति किञ्चित् वक्तुमीहे। प्रथमं पुस्तकं वर्तते गुल्मिनी इति सुरगविगीतिगजलमालिका इति शीर्षकेण प्रणेता अस्य संग्रहस्य काव्यसंग्रहस्य वर्तते प्रतिष्ठितः कविः हरिदत्तः शर्मा। अयं साहित्याकादमी पुरस्कार सम्मानितः, महामहिम राष्ट्रपति सम्मानितः, विश्वभारती समलंकृतः वर्तते। संस्कृत विद्वान् वर्तते, गीतकारः वर्तते। प्रयाग विश्वविद्यालये, इलाहाबाद विश्वविद्यालये आचार्यपदमनेन निर्व्यूढम्। राका प्रकाशनम् इति प्रकाशनगृहतः पुस्तकमिदं प्रकाशितम्। प्रथमं संस्करणं त्रयोविंशत्युत्तर द्विसहस्रतमे वर्षे गताब्दे वा प्रकाशितम्। मूल्यं 300 रूप्यकाणि वर्तते पुस्तकस्यास्य। अत्र प्रतिष्ठितः विद्वान् वर्तते J.E.M. हौबेन्। तस्य आङ्ग्लभाषोपनिबद्धा विस्तृता भूमिका वर्तते। प्रायशः 6 पृष्ठेषु विस्तृता। वाङ्मुखं वर्तते कविना स्वयं संयोजितम्। तत्र परिचाययन् स्वकीयं पुस्तकमिदम् असौ अभिप्रैति। गीतरचनेयं गुल्मिनीति कृतनामधेया। अमरकोशस्य रामाष्टमी टीकायामस्य शब्दस्य व्युत्पत्तिर्विहिता यथा। गुल्मः प्रतानोस्त्यस्याः शाखापत्रसञ्चयः प्रतानः। बहुशाखापत्रपुष्पखचिता लतिकैव गुल्मिनी। गुल्मिनीयं विविधरस भावभरितानां विषयबाहुल्यसंवलितानां गीतानां गुल्मैः प्रतानैर्भरिता इति तु सत्यम्। यद् नानाविषयाः अत्र गीतेषु गजलगीतेषु उत्थापिताः सन्ति। विषयवैविध्यं वर्तते। विदेशेषु बहुशः अटनं कृतं हरिदत्तशर्मणा। अस्मिन् संग्रहे 51 गीतानि तदीयानि लसन्ति। विविधाः भावाः तत्र विन्यस्ताः अभिव्यक्तिं नीताः वा सन्ति। क्वचित् मनोव्यथा प्रकटीकृता, चेतनायाः अनुभवाः अभिव्यक्तिं नीताः। क्वचित् समसामयिक्यः घटनाः विषयीकृताः। बध्यते हि चेतना, पेशावर पैशाचिकं, मधुमासकथा, मरुधरा धूलिः इत्याद्यानि गीतानि अत्र सन्ति। पेशावर पैशाचिकम् इति तु आतंकवादिभिः आतंककारिभिः या घटना चरितार्थतां नीता। यत्किमपि तैः पाकिस्ताने उपक्रान्तं, तेन व्यथितः कविः अत्र स्वमनोभावं व्यनक्ति। पाकस्थिते पेशावरे पैशाचखेला दर्शिता। बर्बरभुशुण्डी चालनैर्हा हा मनुजता धर्षिता। रमणीय बालक कोरकैर्विलसिते विद्यालय वने मत्तैर्गजैराकम्य सहसा मृदुलकलिकाश्चर्विताः इत्यादि कथनं। यत्किमपि तत्र बर्बरैः दुर्दान्तैः क्रूरैः हिंसकैः यत्कृत्यं विहितं, तेन व्यथितः कविः अत्र लिखति। मधुमासकथा अत्र प्रकृतिचित्रणं, निसर्गचित्रणं, सौन्दर्यभावना अभिव्यक्तिं नीता। अरुणैर्नवलैः कुसुमैर्भरिता परितः शाल्मलीमालाः स्फुटिता मञ्जरी रसालतरौ मधुपानरतास्तित्तिरिबालाः। तित्तिरिबाला इति तित्तिलिका इति शब्दोऽपि क्वचित् अन्यैः कविभिः प्रायोजी। तितली इति हिंदी भाषायां
यः कीटः व्यपदिश्यते तत्कृते इति तित्तिरिबाला इति रमणीया काचन अभिव्यक्तिः अत्र विहिता। मरुधरा धूलिः इत्यपि रमणीया रचना वर्तते। न जाने किं किमेति यं निगूहति मरुधरा धूलिः प्रकृतिदेव्याश्चमत्कारो विचित्रा विस्तृता धूलिः इति एतादृशी गीतिर्वर्तते। तत्र सांस्कृतिकबोधोऽपि वर्तते, क्वचित् क्वचित् किञ्चित् ऐतिहासिकी चेतनापि वर्तते। भावाः सन्ति, सरलाभिव्यक्तिर्वर्तते, गहनं किमपि नास्ति, जटिलं किमपि नास्ति, सर्वं सरलं वर्तते हरिदत्त शर्मणः काव्ये इत्येव अलं स्यात् वक्तुं सञ्चरणमिति काव्यं वर्तते। अत्र जलधि नद नदी पर्वतमालां तीर्त्वा नगरशतं दूरदेशमायातो यात्री हरिर्भ्रमति सततम् इति स्वकीयो अनुभवः प्रकटितः। अत्र यात्री शब्दस्य प्रयोगश्चिन्त्यः। हिंदी भाषायां तु बहुधा यात्री भवति, प्रयुज्यते, किन्तु संस्कृते भवति वा न वा इति पण्डिताश्चिन्तयन्तु। यात्रिकः कदाचित् स्यात्, यात्री इति ऋकारान्तः शब्दः स्यात्, यातायातारो यातारः इति गमनार्थकया धातोः निष्पन्नः यात्रिशब्दः स्यात् ऋकारान्तः, किन्तु यात्री इति ईकारान्तः शब्दः पुल्लिङ्गे भवति वा न वा इति पण्डिताः विचारयन्तु। अयं कविस्तु प्रयुङ्क्ते, बहुशः प्रयुङ्क्ते यात्री इति पदम्। कोविड कालकूटम् इति गीतं वर्तते। तत्र या कोविडस्य कराला विकराला लीला वर्तते सा चित्रिता निरूपिता। पुरा यत्र सोल्लास हासा विलासा अहो उत्सवानां प्रतिर्वै विशाला। महामारी कोरोना का क्रांत विश्वे अधुना कीरिता काशपाशा कराला। गेयता सर्वत्र वर्तते। हरिदत्त शर्मणः रचनासु लयः वर्तते, किन्तु समस्या अन्यथा कापि नास्ति। दिल्ली दुर्गाक्रमणम् इति कविता वर्तते, कृषकाणाम् आन्दोलनं विषयीकृत्य। तत्र कृषकाः तावत् धिक्कृताः। एतत् सर्वथा अनुचितं वर्तते। ये संस्कृतपण्डिताः भवन्ति ते सर्वदा सत्तायाः समर्थनं कुर्वन्ति। यत् शासनं करोति तत् प्रतिध्वनन्ति, तस्य प्रतिध्वनिः तेषां रचनासु भवति। यः राजा वर्तते स तु सर्वदा उचितमेव कुर्यात्। यत् किमपि प्रचारं कुरुते तत् सर्वं सत्यमेव स्यात्। ये कृषकाः आन्दोलनं कुर्वन्ति, येषाम् आन्दोलनम् आक्रम्यते, दन्दम्यते, बहवः मृताः, बहवः आत्मघातम् अकुर्वन्। तेषां कीदृशी समस्या इति विश्लेषणं न अनेन कविना विहितं। सूक्ष्मेक्षकया नैव किमपि ज्ञातं, किन्तु भर्त्सनं कृतम्। कृषकैः शासनविधेर्विरुद्धं यान्दोलनमारब्धं सहठयाचना परैः साग्रहं राजवर्त्म संक्षुब्धम् इति तत्र लिखितं। याचना शब्दस्य प्रयोगोऽपि अत्र चिन्त्य इत्येव अलं स्यात्। बहुलिखितं हरिदत्त शर्मभिः। तेषां लेखनी एवमेव निरन्तरं सारस्वत साधनां प्रगुणीकुर्यादित्येव आशास्महे। अपरं पुस्तकं डॉक्टर जोगेन्द्र कुमारस्य वर्तते। अस्य तावत् 3 पुस्तकानि मया प्राप्तानि। किञ्चित् मया वक्तव्यमिति अनेन अहं भृशमनुरुद्धोऽपि किञ्चित् वच्मि। महान् परिश्रमः कृतः, प्रकाशनं नीतं, पुस्तकत्रयं महती सेवा भावना वर्तते। संस्कृतभाषायां किमपि लिखामि इति सर्वथा श्रद्धेया भावना वर्तते। बालगीतगंगा इति प्रथमं पुस्तकं, बर्बरीकम् इति नाटकं द्वितीयं पुस्तकं, मनोमञ्जरी इति काव्यसंग्रहः तृतीयं पुस्तकम् इति 3 पुस्तकानि एतस्य डॉक्टर जोगेन्द्र कुमारस्य मया प्राप्तानि। अयं वर्तते, युवा वर्तते योगेन्द्र कुमारः, उत्साहः अस्य वर्तते।
उत्साहः अस्य वर्धताम्, किन्तु शुद्धं लिखेत् इत्येव केवलं निवेदनं वर्तते। बालगीतगङ्गायां बालोचितानि गीतानि सन्ति। विद्यालयेषु यादृशानि गीतानि गीयन्ते तादृशानि गीतानि संस्कृते लिखितानि। प्रतिभाया उल्लासः नास्ति, किन्तु श्रमः कृतः। न विद्यते यद्यपि पूर्ववासना गुणानुबन्धिप्रतिभानमद्भुतम्। कृतेन यत्नेन च वागुपासिता ध्रुवं करोत्येव कमप्यनुग्रहम् इति दण्डिना काव्यादर्शे अलेखि। तदनुसारेण क्वचित् कदाचित् सरस्वती अनुग्रहं कुर्यात् एतस्मिन् युवानम् उपरि इति वचोभिरेनं वर्धापयामि। प्राक्कथनं यद् लिखितं प्राक्कथन इति शीर्षकं वर्तते संस्कृतभाषायां लिखितं। तत्र प्रातिपदिकं केवलं प्राक्कथन इत्येव लिखितं। प्राक्कथनम् इति लेखनीयम् आसीत्। बालमनसः ईदृशं दर्पणं भवति इदम्। ईदृशं दर्पणं कथं स्यात्? ईदृशः दर्पणः स्यात् इति अहं मन्ये। यस्मिन् भावनात्मिकी ज्ञानात्मिकी इति मुद्रितं, मनोवैज्ञानिकी मानसिक्यादयः संवेदना दृश्यन्ते इति एतादृशानि वाक्यानि सन्ति। पदे पदे अशुद्धयः अत्र सन्ति, गीतेष्वपि अशुद्धयः सन्ति। किन्तु बालकानां कृते रोचकाणि गीतानि स्युः, संशोधनं कृत्वा गेयानि स्युः इति मन्महे। लौहपथगामिनीं रचयामः। गच्छ रे बालक गच्छ विद्यालयं। योगशिक्षा मेघा आगता। कुञ्जरः क्षिपामः। श्रवणकुमारः रामचरितम् इत्येतादृशानि गीतानि अत्र शतं गीतानि सन्ति। अंशुलसाहिलगीते सीते लोहपथगामिनीं रचयामः। ग्रामात् ग्रामं नगरान् नगरं प्रातः सायं खलु चालयामः इति एतादृशी गीत विधा गीत रचना रीतिः एतस्य योगेन कुमारवर्यस्य वर्तते। द्वितीयं पुस्तकं बर्बरीकम्। विषयवस्तु तु आकर्षकं वर्तते। घटोत्कचस्य पुत्रः बर्बरीकः। तस्य कथा तथा महाभारते मया न प्राप्ता। अन्यत्र लोककथासु बर्बरीककथा श्रूयते, पुराणेषु क्वचित् स्यात्, अहं न जानामि, किन्तु बर्बरीकाख्यानं प्राप्यते। बर्बरीकस्य शिरः सर्वं महाभारतयुद्धं पश्यति इत्यपि कथायाम् आख्यायते। समर्पणं कृतं बर्बरीकनाटकस्य। शक्नोति कर्तुं न यथा पृथग् वै सर्पाद् विषं चन्दनतः सुगन्धं। भानो प्रकाशं मधुनो मधुत्वं मातुस्तथा वै ममतां च कोऽपि इति अर्थव्यक्तिः दूरारूढा प्रतीयते। मातुः ममतां पृथक् कर्तुं न कोऽपि शक्नुयात्, यथा सर्पाद् विषं चन्दनतः सुगन्धं पृथक् कर्तुं न शक्यते, तथैव मातुर्ममता मातुः पृथक् कर्तुं न शक्यते इति आशयः प्रतीयते। अनन्तरं वाक्यं यद् वर्तते, स्नेहमयी आदरणीया मातुश्चरणकमलयोः स बहुमानपुरस्सरं समर्प्यते। स्नेहमय्याः आदरणीयायाः मातुः इति लेखनीयम् आसीत्, किन्तु किं क्रियेत? लिखितं योगेन कुमारवर्यैः। प्रदत्तं ते हि पुस्तकत्रयम्। भविष्यत्काले पुस्तकम् अयाचितं न प्रेषयन्तु कृपया युवानः लेखकाः इत्येव निवेदनं। पठितुं न पारयामि। मम भौतिकं मानसिकं सामर्थ्यं तथा अपरिमितम् असीमितं नास्ति, येन यावन्ति पुस्तकानि प्राप्नोमि तावन्ति सर्वाणि पठामि। किन्तु कथावस्तु बर्बरीकनाटकस्य अत्यन्तम् आकर्षकं वर्तते। मुरराक्षसस्य पुत्री वर्तते मोर्वी। तेन बर्बरीकेण कथमियं मोर्वी ऊढा इति कथा
भ्राजते रोचते। अत्र प्रथमे अंके कृष्णः निरूपणं करोति। घटोत्कचस्य संवादः वर्तते इति वृत्तान्तः तेन ज्ञायते यत् कृष्णेन युयुधे इयं मोर्वी अस्याः प्रतिज्ञा वर्तते यत् यः कोऽपि मां वादे युद्धे च पराजयेत तेनाहं विवाहं करिष्यामि इति एतादृशी प्रतिज्ञा अनया विहिता। अनन्तरं च द्वितीयाङ्के एतत् वृत्तं कृष्णेन निवेदितं प्रथमाङ्के। अनन्तरं च द्वितीयाङ्के बर्बरीकस्य जन्म कैशोर्यं यौवनं च वर्णितं। तृतीयाङ्के बर्बरीकस्य तपश्चर्या वर्णिता। अत्यन्तमेव कठिनं तपस्तेपे अयं बर्बरीकः कयापि द्रुहद्रुहा इति संज्ञप्तया राक्षस्या युयुधे तां च मृत्यु मुखे प्रावेशयत्। अनन्तरं च सिद्धाम्बिका अपराजितां नाम वैष्णवी महाविद्यां प्राप्तुं तेन तपः करणीयमिति उपदिशति। अनन्तरं च केनापि सन्यासिना तस्य संवादः जायते। अनन्तरं च सर्पराजेन तस्य संफेटो जायते। नागकन्याभिः तस्य संवादो जायते। अनन्तरं च पाण्डवानां वृत्तं वर्तते। बर्बरीकस्य भीमसेनेन सह संवादः वर्तते। भीमसेनः बर्बरीकेण तत्र निवार्यते सरोवरात् जलं पातुम् इति एतादृशं वृत्तं वर्तते। पञ्चमे अङ्के महाभारतयुद्धकाले बर्बरीकः तत्र प्राप्नोति स्वपिता मह्या मात्रा मौर्व्या च आज्ञप्तः बर्बरीकः युद्धप्राङ्गणं प्राप्नोति। कृष्णार्जुनौ तं पश्यतः एताद्वृत्तं वर्तते इति बर्बरीकः कृष्णस्य वचनं श्रुत्वा स्वकीयं मस्तकं निकृत्य कृष्णस्य हस्तयोः समर्पयति। कृष्णस्य स्वकीयं श्याम इति नाम तस्मै प्रददाति। खाटू श्याम इत्यपि कश्चन देवः पूज्यते। अयमेव बर्बरीकः खाटू श्याम इति नाम्ना पूज्यते। तस्य मन्दिराणि सन्ति इति मया ज्ञायते। एतद् वृत्तमत्र उपनिबद्धम् उत्साहः नाट्यरचनायाः परिलक्ष्यते। किन्तु व्याकरणं प्रथमं सम्यक् अध्येयं नाट्यकर्त्रा। द्वितीयाङ्के प्रथमः श्लोकः वर्तते ओजस्वीं खलु तेजस्वीं भानुरिव च कान्तिमान् अजनयत् सुतं मौर्वी यद्वितीयं मनोहरम् इति कथं स्यात्। मौर्वी यद्वितीयं मनोहरम् ओजस्वीं तेजस्वीं भानुरिव कान्तिमान् सुतम् अजनयत् इति एतादृशं वाक्यं वर्तते। कस्यचित् वैयाकरणस्य सम्पर्कं विधाय एतत् सर्वं यदि अशोधयिष्यत तर्हि शोभनम् अभविष्यत्। तृतीयं पुस्तकं मनोमञ्जरी इति वर्तते योगेन्द्रकुमारस्य। समदर्शी प्रकाशनम् इति प्रकाशनात् सर्वाणि पुस्तकानि प्रकाशितानि। एतत् पुस्तकं 32 वर्षे प्रकाशितम्।
मनोमञ्जर्यां स्फुटरचनाः सन्ति। मनसो मञ्जरी अत्र विकसिता ग्रन्थकर्तुः अत्र पान्थाहि ये बिभ्यति कण्टकेभ्यो लक्ष्यं सदा ते खलु प्राप्नुवन्ति लक्ष्यं सदा ते खलु नाप्नुवन्ति कष्टान् अदृष्ट्वा सततं चलन्ति ते प्राप्नुवन्त्यत्र सदैव लक्ष्यम् इति विचारस्तु साधुर्विहितः। किन्तु कष्टान् अदृष्ट्वा इति कथं स्यात्? कष्टानि अदृष्ट्वा इति स्यात्। कष्टशब्दः यथा अहं जानामि नपुंसकलिङ्गे वर्तते, तो कष्टान् दृष्ट्वा वा अदृष्ट्वा वा इति द्वितीयान्तं कष्टान् इति न भविष्यति इत्येव उक्त्वा विरमामि। पुस्तकानि यानि यानि अयाचितानि प्राप्यन्ते यदि तेषां प्रेषकाः अहं किञ्चित् लेखिष्यामि तान्यधिकृत्य किञ्चित् वदिष्यामि वा इति अपेक्षया प्रेषयन्ति तर्हि तथा नैव कुर्वन्तु इत्येव केवलं प्रार्थयामि। भूयो भूयो धन्यवादाः। नमो नमः।